तदाहं दर्भेष्वादेनः दर्भान् धारयमाणः पवित्रः प्राणानायम्या मुक्सारि मुक्कु मूసుకోండి ओं भोः वं भवः पुंसवः वं महाः वञ्जनः वन्दवः ओं सत्यं ओं तत्सवितुर्वरे अग्निं भगो देवस्वरेमहे ध्योजनः पूजयात्मा भवत्यो दीर्घः पापोत्खमस्तवरों చెప్పండి శ్రీ గోవింద గోవింద గోవిందాయ నమః महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलिजुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरप्रदेशे कृष्णा कावेरी मध्यदेशे आदिवराहक्षेत्रे सुवर्णमुखरी नदी समीपे पद्मावती नायिक्ष्याः सन्निधौ भगवत् भागवत आचार्य सन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमाणेन प्रभवादि षष्ठी संवत्सराणां मध्ये श्री क्रोधनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे सप्तम्यां रेवती नक्षत्र युक्त वासरः स्थिरवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण सकल विशेषेण विशिष्टायाम् अस्यां शुभदिदौ श्रीमान् गोत्रोद्भवस्य मी गोत्रमो पेरु नक्षत्रं చెప్పుకోండి చెప్పండి మమ కుటుంబస్య क्षेमः स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं महालक्ष्मी परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं मम गृहे सर्वमंगल कार्याणि अनुकूल सिद्ध्यर्थं मम गृहे सकल शोक शत्रु निवारण सिद्ध्यर्थं मम गृहे सकल भूत प्रेत पिशाची बाधा निवृत्ति सिद्ध्यर्थं मम गृहे सकल विषहरण निवारण सिद्ध्यर्थं मम गृहे सकल संपत्कर सिद्ध्यर्थं मम गृहे श्री सकल विद्या प्राप्ति द्वारा अखंड ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं पद्मावत्याः पादारविन्दयोः प्रातःकाल समये कन्यादान महोत्सवम् आचार्य मुखेन करिष्ये प्रथमतः निर्विघ्न परसमाप्ति अवाप्ति सिद्ध्यर्थं विश्वक्सेन आराधनं करिष्ये तदङ्गत्वेन स्थलशुद्ध्यर्थं देहशुद्ध्यर्थं आत्मशुद्ध्यर्थं द्रव्यशुद्ध्यर्थं शुद्ध्यर्थ शुद्ध्यर्थं शुद्धि पुण्याः वचनं करिष्ये तदङ्गत्वेन कन्यादान महोत्सवं शान्तकल्याण रूपेण आचार्य श्रीहस्तेन करिष्ये इति संकल्प्य अमोवारं प्रार्थना చేయండి
पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतु गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयज्ञस्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 स्वप्नयेनाग्नेसि चक्रमा वयम् सूर्यो मातस्मादेन सो विश्वान्मुञ्चत्वज्ञः सः यद्ग्रामे यदरण्ये यत्सभायां यदिन्द्रिये यच्छोद्रे यदर्ये यदेन चक्रमा वयम् यदेकस्याद्धर्माणि तस्यावयज नमसे तदापो अग्निया इति वरुणे दिशपामहे ततो वरुणनो मुञ्च अवभ्रथनि चुम्बननि चेरुरासिनि चुम्बुणा अवदेवेर्देवकृतमेनो याक्ष्यवमर्त्यैर्मर्त्याकृतं पुरुरावणो देवर्षस्पाहे समुद्रे ते हृदयमप्सन्तः सन्ताविषन्तोषधेरुतापाः स्वमेत्रिया न आप ओषधयः सन्तु दुर्मेत्रियास्तस्मै सन्तो ओस्मान् वेट्टियं च वयं विष्मः ध्रुपदादेवमुच नस्मिन्न स्नातो मलादिवा पूतं पवित्रेणेवाज्यमापशुन्धं तुमेन सह उद्वयन्तमासस्परेष्वः पश्यन्त उत्तरम् एवं देवत्रासौर्यमगन्मज्योतिरुत्तमम् अपो अद्यान्वाचारिषज्ञरसेन समसृक्ष्महे पयस्वानग्न आगामन्दं मासज्ञसृजवर्चसा प्रजया च धनेन च येधो अस्य धिषेमहे समिदासितेजो मयेद्धेः समावावर्त्य पृथिवे समुषा समुसूर्याः समुविश्वमिदं जगत् वैश्वानरज्जादर्भोयासं विभोन् कामान् यष्णवै भो स्वाहा लोमानि प्रय अभ्यादधामि समिधमग्नां व्रतपते त्वयि रतञ्च श्रद्धां चोपयेमेन्धे त्वादीक्षितो अहं यत्र ब्रह्मा च क्षत्रं च सम्यं च उचरतः सह तल्लोकं पुण्यं प्रज्ञेशं यत्र देव सहाग्निना यत्रेन्द्रश्च वायुश्च सम्यं च उचरतः सह तल्लोकं पुण्यं प्रज्ञेशं यत्र सेदिर्न विद्यते अग्नेषु नादे अग्नेषु पृच्छतां परोः गन्धस्ते सोमामवतु मदाय रसो अच्युतः
सिञ्चन्ति परे सिञ्चन्त्युत्सञ्चन्ति पुनन्ति च सुराय बभ्रुवै मदे किं त्वा वदति किं त्वः धानावन्तं करम्भिनामपोपवन्दमुग्धिनम् इन्द्रप्रातर्जोषस्वनः बृहदिन्द्राय गायतमरोतो वृत्रहन्तमम् येन ज्योतिरजनयन् वृतावृधो देवं देवाय जाग्रेवे अध्वर्यो अद्रेभ्यः सुतज्ञ सोमं पवित्र आनय पुणेहेन्द्राय पातवे यो भूतानामधिपतिर्यस्मिन् लोका अधिश्रुताः यैषे महतो महाज्ञस्तेन गृह्णामि त्वामहं मये गृह्णामि त्वामहम् उपयाम गृहीतोऽस्त्यश्विभ्यां त्वा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्ने येषते योनिरश्विभ्यां त्वा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्ने प्राणपामे अपानपाश्चक्षुष्प स्वाक्षपाश्च मे वाचो मे विश्वभेषजो मनसोऽसि विलायकः अश्विना कृतस्य ते सरस्वती कृतस्येन्द्रेण सूत्राम्ना कृतस्य उपाहोतस्य भक्षयामि समेद्ध इन्द्र उषसा मनीके पुरोरुचा पूर्वकृद्वावृधानः प्रभर्देवेस्त्रज्ञशता वज्राबाहुर्जघान वृत्रं विदुरो ववार नरासज्ञशप्रतिशो रोमिमानस्तनूनपात्प्रति यज्ञस्य धामा गोभर्वपावान् मधुना समञ्जन् हिरण्ये चन्द्रे याजते प्रचेतोः हीलितो जातवेद अनिष्कृतो विरालग्ने क्षत्रभृद्देह हीलितो देवैर्हरेवां अभृष्टिराजुक्पान् समिधा समिद्धः हीलितो देवैर्हरेवां अभृष्टिराजुक्पानो हविषा शब्दमानः पुरन्दरो गोत्रभिद्वज्राबाहुरायात् यज्ञमुपनो जुषाणः जुषाणो बर्हिर्हरेवान्न इन्द्रः प्राचेनज्ञ सेदत्प्रदिशा पृथिव्याः पुरप्रथा प्रथमानज्ञस्यो नमादित्य रक्तं वसोभिः सजोषाः केन्द्रान्दरः कवश्यो धावमाना वृषाणयन्त जनाय स्वपत्नेः द्वारो देवेरभितो विश्रायन्ताज्ञ सुवीरा वीरं प्रथमानामहोभ्ये उषासा नक्ता बृहते बृहन्तं पयस्वते सुदुर्घेशो रमीन्द्रम् तन्तुं ततं प्रशसा संवयन्ते देवानां देवं यजतस्वरुक्मे देव्यामिमानामनुषः पुरुत्राहोदार इन्द्रं प्रथमा सुवाचा मूर्धन्यज्ञस्य मधुना दधाना प्राचीनं ज्योतिर्हविषा वृधाता तिस्रो देवैर्हविषा वर्धमाना इन्द्रं जुषाणा जनयो न पत्ने अच्छन्नं तं पयसा सरस्वतीला देवे भारते विश्वदोर्तेः त्वष्टा दधच्चुष्ममिन्द्राय वृष्णपाको चष्टर्यशसे पुरोणे वृषाय जन्वृषाणं भोरेरेतामूर्धन् यज्ञस्य समानक्तो देवान्
वनस्पतिरवसृष्टो न पाशयस्मन्यासमञ्जञ्छामिता न देवा इन्द्रस्य हव्यैर्जठरं प्रणानस्वदादियज्ञं मधुना घृतेन स्तोकानामिन्दं प्रदेशो रयिद्रो वृषायमानो वृषभस्तोर्भाषाट् वृतप्रुषमनसा मोदमाना स्वाहा देवा अमृता मादयन्ताम् आयात्इन्द्रो वास उपनयिह स्तुतः स धमादस्तुषुराः वावृधानस्तवेषेर्यस्य पूर्वेर्द्यौर्नक्षत्रमभिभूति पुष्यात् आन इन्द्रो दूरादान आसादभिष्टे कृतवासे यासदुग्रः ओ ज्येष्ठभर्नृपतिर्वज्रबाहुः सङ्गे समत्सो तुर्वणः प्रतन्योन् आन इन्द्रो हरे भर्यात्वच्छार्वाचे नवसे राधसे च तिष्ठाति वज्रे मघवाविरप्षेमै यज्ञमनो नो वाजसातौ रातारमिन्द्रमवितारमिन्द्रज्ञ हवे हवे सुहवज्ञशो रमिन्द्रम् होयामि शक्रं पुरोहोतमिन्द्रज्ञ स्वस्ति नो मघवाधात्पिन्द्राः इन्द्रसूत्रमा स्ववाम् अवोभिः स्वमृळीको भवतु विश्ववेदाः बाधतां वेषो अभयं कृणोतु सुवेद्यस्य पतयस्यामा तस्य वयज्ञसो मतौ यज्ञयस्यापि भद्रे सौमनसे स्यामा ससूत्रमा स्ववाम् इन्द्रो अस्मे आराच्यद्वेष स नुतुर्यो योतो आमन्द्रैरिन्द्रहरे भर्याहि मयोररोमभिः मा त्वाके जन्यमन्मिन्न पाशिनोति धन्वे बतां एवेदिन्द्रं मृषाणं वज्रबाहुं वसिष्ठासो अभ्यर्च्यन्त्यर्कैः स नस्तुतो वीरबद्धातु गोमद्योऽयं पात स्वस्तिभिः सदो नः समेद्धो अग्निरश्विना तप्तो घर्मो विराट् सुतः दुहे धेनुः सरस्वती सोमज्ञ शुक्रमिहेन्द्रियम् तनोपाभिषजा सुतेष्विनो भा सरस्वते मध्वारजाग्नेन्द्रियमिन्द्राय पथभर्वहोन् इन्द्रायेन्द्रज्ञ सरस्वते नराशज्ञसेन नग्नहुम् अधातामश्विना मधुभेषजं भिषजा सुते आजुक्पाना सरस्वतेन्द्रायेन्द्रियाणि वीर्यम् इळाभिरश्विना इषज्ञसमोर्यज्ञसज्ञरयन्दधो अश्विना नमोच सुतज्ञ सोमज्ञ शुक्रं परिश्रुता सरस्वती तमा भारद्बर्हिषेन्द्राय पातवे कवश्यो न व्यचस्वतेरश्वेभ्यान्न दुरोदिशः इन्द्रो न रोदसी उभे दुहे कामान् सरस्वते उषासा नक्तामश्विना दिवेन्द्रज्ञ सायमिन्द्रियैः सञ्जानाने सुपेशसा समञ्जाते सरस्वत्या पातन्नो अश्विना दिवा बाहिनक्तज्ञ सरस्वती देव्या होताराभिगजा पातमिन्द्रज्ञ सचा सुते तिस्रस्त्रेधा सरस्वत्यश्विना भारतेळा तीव्रं पारे श्रुता सोममिन्द्राय सुषुर्मदम्
अश्विना भेषजं मधो भेषजन्नः सरस्वती इन्द्रे त्वष्टा यशश्रियज्ञ रोपमधुस्वते ऋतुथेन्द्रो वनस्पतिश्शशमानः परिश्रुता कीलालमश्विभ्यां मधु दुहे धेनुः सरस्वती गोभिर्न सोममश्विनामासरेण परिश्रुता समाधातज्ञ सरस्वत्या स्वाहेन्द्रे सुतं मधु अश्विना हविरिन्द्रियन्नमोचैर्धिया सरस्वती आशुक्रमासुराद्वसो मघमिन्द्राय जभ्रेरे यमश्विना सरस्वती हविषेन्द्रमवर्धयन् सबिभेद बलम् अघन्नमोजा आसुरे स च तमिन्द्रं पशवः स चाश्विनो भा सरस्वती दधाना अभ्यानोषत हविषा यज्ञ इन्द्रियैः य इन्द्रियं दधुः सविता वरुणो भगः ससूत्रामा हविष्पादर्यजमानाय सश्चता सविता वरुणो दधत्यजमानाय दासुषे आदत्तनमोचैर्वसो सूत्रामा बलमिन्द्रियम् परो नक्षत्रमिन्द्रियं भगेन सविता श्रियम् सूत्रामा यशसा बलं दधाना यज्ञमाशत अश्विना गोभिरिन्द्रियम् अश्वेभिर्वीर्यं बलम् हविषेन्द्रज्ञ सरस्वती यजमानमवर्धयन् ताना सत्या सुपेशा सा हिरण्यवर्तने नरा सरस्वती हविष्मतेन्द्रकर्मा सुनोवता ताभिषजा सुकर्माणा सा सुदुघा सरस्वती सवृत्रः शतक्रतुरिन्द्राय दधुरिन्द्रियम् यवज्ञसुरामामश्विना नमोजा असुरे स च विपिपाना सरस्वती इन्द्रं कर्म स्वावता पुत्रमेव पितरा अश्विनोभेन्द्रावधः काव्यैर्भग्नसनाभिः यत्स्वरामं व्यपेवश्चेभिः सरस्वती त्वा मघवन्नभिष्णक् यस्मिन् अश्वासर्षभासा उक्षणो वशामेष अवसृष्टा स आहूतोः कीलालपे सोमा पृष्ठाय वेधसे हृदामतिञ्जनय चारो मग्नये अहाव्यग्ने हविरास्येते सृचे वाघृतं चम्बे वसोमाः वाजसनिज्ञरयमस्मे सुवीरं प्रशस्तं धेहि यशसं बृहन्तम् अश्विना तेजसा चक्षुः प्राणेन सरस्वती वीर्यं वाचेन्द्रो बलेनेन्द्राय दधुरिन्द्रियं गोमादूषुणा सत्याश्वावद्यातमश्विना वर्ते रुद्रा नृपाय्यं न यत्परो नान्तार आदधर्षद्विषन्वसु दुःशज्ञ सोमर्त्यो रिपुः तान आवोह्लमश्विना रयं विषङ्गसन्दृशं धृष्ण्याः वरिवो विदम् पावकानः सरस्वती वाजेभिर्वाजिने पते यज्ञं वष्ट्वधिया वसुः चोदयित्रे सुनृतानां चेतन्ते स्वमतीनां यज्ञं दधे सरस्वती
महो अर्णः सरस्वते प्रचेदयति केतुना धियो विश्वा विराजति इन्द्रायाहि चित्रभानो सुता इमे त्वायवाः अन्वेभिस्तना पूतासाः इन्द्रायाहि धियेषितो विप्रजोतः सुतावतः उपब्रह्माणि वाघताः इन्द्रायाहि तो जान उपब्रह्माणि हरिवः सुते दधिष्वनश्चनाः अश्विना पिबतां मधुसरस्वत्या सजोषसा इन्द्रसूत्रामावृत्रः युषन्ताग् सौम्यं मधु विश्वकर्मेति विश्वकर्मा आवीति द्याम् और्नोत् महिना विश्वचक्ष इति विश्वचक्षाः किं स्वितवनं कः उ सः वृक्षः आसीत् यतः द्यावा पृथिवी इति द्यावा पृथिवी निष्टतक्षुरिति निहिततक्षुः मनीषिणः मनसा पृच्छत इत ऊतत् यत् अध्यतिष्ठदित्यधि अतिष्ठत् भुवनानि धारयन् या ते धामानि परमाणि या अवमा या मध्यमा विश्वकर्मन्निति विश्वकर्मन् उत इमा शिक्षा सखिभ्य इति सखीभ्यः हविषि स्वधाव इति स्वधावः स्वयं यजस्व तनुवं जुषाणः वाचः पतिं विश्वकर्माणमिति विश्वकर्माणम् ऊतये मनोयुजमिति मनः युजं वाजे अद्याहुवे मासः नः नेदिष्ठा हवनानि जोषते विश्वशम्भुरिति विश्वशम्भुः अवसे साधुकर्मेति साधुकर्म विश्वकर्मन्निति विश्वकर्मन् हविषा वावृधानः स्वयं यजस्व तनुवं जुषाणः मुह्यन्तु अन्ये अभितः सपत्नाः इह अस्माकं मघवेति मघवा सूरिः अस्तु विश्वकर्मन्निति विश्वकर्मन् हविषा वर्धनेन त्रातारम् इन्द्रम् अकृणोः अवध्यम् तस्मै विषः समिति अनमन्त पूर्वीः अयम् उग्रः विहव्य इति विहव्यः यथा असत् समुद्राय वयुनाय सिन्धूनां पतये नमः नदीनां सर्वासां पित्रे जुहुत विश्वकर्मण इति विश्वकर्मणे विश्व अमर्त्यं हविः उदिति एनम् उत्तरामित्युत्तरां नया अग्ने घृतेन आहुतेत्या आहुता राजः पोषेण समिति सृजा प्रजयेति प्राजया च धनेन च इन्द्र इमम् प्रतरामिति प्रातरां कृधि सजातानामिति सा जातानाम् असत् वशी समिति एनं वर्चसा सृजा देवेभ्यः भागधा इति भागधाः असत् यस्य कुर्मः हविः गृहे तम् अग्ने वर्धया त्वं तस्मै देवाः अधीति ब्रवन् अयं च ब्रह्मणः पतिः उदिति ऊत्वा विश्वे देवाः अग्ने भरन्तु चित्तिभिरिति चित्तिभिः सह नः भव शिवतम इति शिवातमः सुप्रतीक इति सुप्रतीकः विभावसुरिति विभावसुः पञ्चादिशः दैवीः यज्ञम् अवन्तु देवीः अपेति अमतिं दुर्मतिमिति दुःमतिं बाधमानाः राजः पोषे यज्ञपतिमिति यज्ञपतिम् आभजन्तीरित्या आभजन्तीः राजः पोषे अधीति यज्ञः अस्तात् समिद्ध इति समिद्धे अग्नौ अधीति मामहानः उक्थपत्र इत्युक्थपत्रः ईड्यः गृभीतः तप्तं घर्मं परिगृह्येति परिगृह्य अयजन्त ऊर्जा यत् यज्ञम् अशमन्त देवाः दैव्याय धर्त्रे जोष्ट्रे देवश्रीरिति देवश्रीः श्रीमणा इति श्रीमणाः शतपया इति शतपयाः परिगृह्येति परिगृह्य देवाः यज्ञम् आयन् सूर्यरश्मिरिति सूर्यरश्मिः
हरिकेश इति हरिकेशः पुरस्तात् सविता ज्योतिः उदिति अयान् अजस्रं तस्य पूषा प्रसवमिति प्रसवं याति देवः सम्पश्यन्निति सम्पश्यन् विश्वा भुवनानि गोपा इति गोपाः देवाः देवेभ्यः अध्वर्यन्तः अस्थुः वीतं शमित्रे शमिता यजध्यै तुरीयः यज्ञः यत्र हव्यम् एति ततः पावकाः आशिष इत्याशिषः नः जुषन्त विमान इति विमानः एषः दिवः मध्ये आस्ते आपप्रिवानित्य आपप्रिवान् रोदसी इति अन्तरिक्षं सः विश्वाचीः अभीति चष्टे घृताचीः अन्तरा पूर्वम् अपरं च केतुम् उक्षा समुद्रः अरुणः सुपर्ण इति सुपर्णः पूर्वस्यायोनिं पितुः एति विवेश मध्ये दिवः निहित इति निहितः पृश्निः अश्मा पीति चक्रमे रजसः पाति अन्तौ इन्द्रम् विश्वाः अविवृधन् समुद्रव्यचसमिति समुद्रव्यचसं गिरः रथितममिति रथितमं रथीनां वाजानां सत्पतिमिति सत्पतिं पतिं सुम्नहुरिति सुम्नहुः यज्ञः देवान् एति च वक्षत् यक्षत् अग्निः देवः देवान् एति च वक्षत् वाजस्यामा प्रथवेनेति प्रसवेन उद्ग्राभेणेत्युत्ग्राभेण उदिति अग्रभीत् अथ सपत्नान् इन्द्रः मे निग्राभेणेति निग्राभेण अधरान् अकः उद्ग्राभमित्युत्ग्राभं च निग्राभमिति निग्राभं च ब्रह्मा देवाः अविवृधन् अथ सपत्नान् इन्द्राग्नि इति इन्द्र अग्नि मे विशूचीनान् वीति अस्यता आशुः शिशानः वृषभः न युध्मः घनः क्षोभनः चर्षणीनां संक्रन्दन इति संक्रन्दनः अनिमिष इत्यनिमिषः एकवीर इत्येकवीरः शतं सेनाः अजयत् साकम् इन्द्रः संक्रन्दनेनेति संक्रन्दनेन अनिमिषेणेत्यनिमिषेण जिष्णुना युत्कारेणेति युत्कारेण दुष्यवनेनेति दुहोच्यवनेन धृष्णुना तत् इन्द्रेण जयता तत् सहध्वं युधः नरः इषुहस्तेनेतिषु हस्तेन वृष्णा सह इषुहस्तैरितिषु हस्तैः सह निषङ्गिभिरिति निषङ्गिभिः वशी सग्स्रष्टेति संस्रष्टा सह युधः इन्द्रः गणेन सगं सृष्टजिदिति सगं सृष्टाजित् सोमपा इति सोमापाः बाहुशर्धीति बाहुशर्धी ऊर्ध्वधन्वेत्यूर्ध्वधन्वा प्रतिहिताभिरिति प्रतिहिताभिः अस्ता बृहस्पते परीति धीया रथेन रक्षोहेति रक्षः अमित्रान् अपबाधमान इत्यपबाधमानः प्रभञ्जन्निति प्रभञ्जन् सेनाः प्रवृण इति प्रवृणः युधा जयन् अस्माकम् एधि अविता रथानां गोत्रभिदमिति गोत्रभिदम् गोविदमिति गोविदम् वज्रबाहुमिति वज्रबाहुम् जयन्तम् अज्मा प्रमृणन्तमिति प्रमृणन्तम् ओजसा इमम् सजाता इति साजाताः अन्विति वीरयध्वम् इन्द्रम् सखायः अनुसमिति रभध्वम् बलविज्ञाय इति बलविज्ञायः स्थविरः प्रवीर इति प्रवीरः सहस्वान् वाजी सहमानः उग्रः अभिवीर इत्यभिवीरः अभिसत्त्वेत्यभिसत्त्वा सहोजा इति सहजाः जयित्रम् इन्द्रारथम् एति तिष्ठ गोविदिति गोवित् अभीति गोत्राणि सहसा गाहमानः अदायः वीरः शतमन्युरिति शतमन्युः इन्द्रः दुष्यवन इति दुहोच्यवनः पृतनाशाट् अयुध्यः अस्माकं सेनाः अवतु प्रेति युत्स्विति युतुसु इन्द्रः आसा नेता बृहस्पतिः दक्षिणा यज्ञः पुरः एतु
सोमः देवसेनानामिति देवसेनानाम् अभिभञ्जतीनामित्यभिभञ्जतीनाम् जयन्तीनां मरुतः यन्तु अग्रे इन्द्रस्य वृष्णः वरुणस्य राज्ञः आदित्यानां मरुतां शर्धः उग्रं महामनसामिति महामनसां भुवनच्यवानामिति भुवनाच्यवानां घोषः देवानां जयताम् उदिति अस्तात् अस्माकम् इन्द्रः समृतेष्विति समृतेषु ध्वजेषु अस्माकं याः इषवः ताः जयन्तु अस्माकं वीराः उत्तर इत्युत्तरे भवन्तु अस्मान् देवाः अवता हवेषु उदिति हर्षया मघवन्निति मघवन् आयुधानि उदिति सत्वना मामकानां महागंसि उदिति वृत्रहन्निति वृत्राहन् वाजिनां वाजिनानि उदिति रथानां जयताम् एतु घोषः उपप्रेति इता जयता नरः स्थिराः वः सन्तु बाहवः इन्द्रः वः शर्मा यच्छतु अनाधृष्या इत्यनाधृष्याः यथा असथा अवसृष्टेत्यवसृष्टा अपरेति पता शरव्ये ब्रह्म सगंशितेति ब्रह्म सगंशिता कल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोपसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानाथपज्ञस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
चक्षुः देवानाम् उतामर्त्यानाम् यक्षमाणाः भृगुभिरिति भृगुभिः सजोषा इति सा जोषाः सुवः यन्तु यजमानाः स्वस्ति नक्तोषासा समनसेति सा मनसा विरूपे इति विरूपे धापयेते इति शिशुम् एकं समीची इति द्यावा क्षामा रुक्मः अन्तः वीति भाति देवाः अग्निं धारयन् द्रविणोदा इति द्रविणः दाः अग्ने सहस्राक्षेति सहस्र अक्ष शतमूर्धन्निति शतमूर्धन् शतं ते प्राणा इति प्राणाः सहस्रम् अपाना इत्यपानाः त्वं साहस्रस्य राजः ईशिषे तस्मै ते विधेम वाजाय स्वाहा सुपर्ण इति सुपर्णः असि गरुत्मान् पृथिव्यां सीदा पृष्ठे पृथिव्याः सीदा भासा अन्तरिक्षं येति प्रणा ज्योतिषा दिवम् उदिति स्तभाना तेजसा दिशः उदिति दृगम्ह आजुह्वान इत्या आजुह्वानः सुप्रतीक इति सुप्रतीकः पुरस्तात् अग्ने स्वां योनिम् एति सीदा साध्या अस्मिन् सधस्थ इति सधास्थे अधीति उत्तरस्मिन्नित्युत्तरस्मिन् विश्वे देवाः यजमानः च सीदत प्रेद्ध इति प्राइद्धः अग्ने दीदिः पुरहानः अजस्रया सूर्म्या आयविष्ठा त्वां शश्वन्तः उपेति यन्ति वाजाः विधेम ते परमे जन्मन् अग्ने विधेम स्तोमैः अवरे सधस्थ इति सधास्थे यस्मात् योनेः उदारिथेत्युत आरिथ यजे तं प्रेति त्वे इति हवीगुंषि जुहुरे समिद्ध इति समिद्धे एतां सवितुः वरेण्यस्य चित्राम् एति अहं वृणे सुमतिमिति सुमतिं विश्वजन्यामिति विश्वजन्याम् याम् अस्या कण्वः अदुहत प्रपीनामिति प्रपीनाम् सहस्रधारामिति सहस्रधाराम् पयसा महीं गां सप्त ते अग्ने समिध इति समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्राः सप्तधेति सप्तधा त्वा आयजन्ति सप्त योनिः एति प्रणस्व घृतेन ईदृङ् च एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणि सप्तहोत्राः सप्तधा त्वा यजन्ति सप्तयोनीरापृणस्व घृतेन स्वाहा इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा स्वाहा तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः दिवीव चक्षुरात तग् स्वाहा तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा